प्राणेभ्यामपवादामहे तान् वसवो रुद्रा आदित्या उपरिस्पृशन्मोऽग्रं चेत्तारमभिराजमग्रन् अर्वाञ्चमिन्द्रममृतो हवामहे योगो जिद्धनजिनस्वजिव्यः इमन्नो यज्ञं विहवेदुषश्वास्मकुर्वो हरिवो मेदिनं त्वाम् देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमूर्जन्तुहाना धेनुर्वाकस्मानुपदुष्टुदयितो अयं मुहूर्तः सुमुहूर्तो अस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला अयो संस्मरणात् पुंसां सर्वतो जयमङ्गलम् लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्दीवरस्यापो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तुते हरि ओम विघ्नत्वान्तनिवारणैः कतरणैर्विघ्नाटवीहस्यवाट् विघ्नव्यालकुलत्तमत्तगरुडो विघ्नेव पञ्चाननः विघ्नोत्तुङ्गगिरिप्रवेदनपरिर्विघ्नाब्धिकुम्भोद्भवो विघ्नगौगगनप्रचण्डपवनो विघ्नेश्वरः पातुरः सकलदेवतानुग्रहप्रसादेन संकल्पित सर्वकार्यं दिग्विजयोस्तु तथास्तु शतञ्जीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुः मरुतयेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति हरिः ओम्। Thank you so much.